महदिदं प्रमोदस्य स्थानम्। अस्मद्गुरुवर्याणाम् अमोघसङ्कल्पानां परमानुग्रहेण लब्धजन्मायं परिसरः प्रतिवर्षं समेधमानविभवः दृश्यते। अत्र भगवत्याः श्री शारदा परमेश्वर्याः तत्स्वरूपाणाम् अस्मद्गुरूणाञ्च परमानुग्रह एव निदानभूतः चकास्ति। तद्वत् अत्र ये अध्यापकाः सन्ति शास्त्रेषु कृतभूरिपरिश्रमाः विद्वच्छब्दव्यपदेश्याश्च तेषां परिश्रमोऽपि कारणं, तथा ये विद्यार्थिनः महत्या श्रद्धया साम्प्रदायिकविद्यायां रुचिम् आवहन्तः तदध्ययनार्थम् अत्र समागताः सन्ति, अध्ययनं च कुर्वन्ति, तेषामपि यः विद्यायां श्रद्धा वर्तते सापि अत्र कारणं भवति। तत्र मनुष्याणां प्रायः 100 वत्सराः आयुः भवति इति शास्त्रे उच्यते। तत्र प्रारम्भप्रभृति प्रायः 25 वत्सराः विद्याध्ययनार्थं विद्यासम्पादनार्थम् अस्माभिः विनियोक्तव्याः। यतोहि विद्यायाः अभ्यासः अत्यन्तम् आवश्यकः भवति अस्माकं। यः विद्यावान् भवति स एव समेषां जनानां मार्गदर्शनं कर्तुं प्रभवति। यः विद्याविहीनः भवति सः विवेकरहितः सन् स्वयं अमार्गे गच्छति, अन्यानपि अमार्गगामिनः विदधाति च। अतः यः विद्यावान् भवति सः अन्येषां मार्गदर्शनं कर्तुं प्रभवति। अतः विद्याभ्यासः अत्यन्तम् आवश्यकः। अत एव अस्मत्सम्प्रदाये यदा शिशूनां किञ्चिदिव ज्ञानम् उत्पन्नं भवति, इत्युक्ते एवं रीत्या द्वित्राणि वचांसि यदा शिशवः वक्तुं प्रभवन्ति तस्मिन्नेव काले प्रथमतः अक्षराभ्यासं विधाय विद्यायाः अभ्यासः प्रारभ्यते। कुतः इत्युक्ते विद्याभ्यासे विलम्बः न कर्तव्यः, शीघ्रं। यतोहि ततः पूर्वं तु यदा द्वित्राण्यपि वचांसि वक्तुं न प्रभवन्ति शिशवः, ततः पूर्वं तु विद्याभ्यासः नैव कर्तुं शक्यते। अतः यदा द्वित्राणि वचांसि वक्तुम् आरभन्ते ततः प्रभृत्येव विद्याभ्यासः आरम्भणीयः। यतोहि अध्येतव्यं बह्वस्ति। अतः यावत् शीघ्रम् अस्माभिः विद्याभ्यासः आरभ्यते तावन्तः विषयाः अस्माभिः ज्ञातुं शक्येन। अतः विद्याभ्यासे विलम्बो न कर्तव्यः इति धिया प्रथमतः अक्षराभ्यासः क्रियते, तदनन्तरं विद्याभ्यासश्च प्रारभ्यते। तत्तत् योग्यतानुसारं विद्याभ्यासः तत्तद्वयसि यादृशः विद्याभ्यासः योग्यो भवति तादृशं विद्याभ्यासं कर्तुं सर्वामपि व्यवस्थां
ये ज्येष्ठाः सन्ति ते कल्पयन्ति। कुतः इत्युक्ते विद्या अत्यन्तं मुख्या भवति, विद्याभ्यासः अवश्यं कर्तव्यो भवति। यदि प्रारम्भप्रभृति 25 वत्सरेषु विद्याभ्यासः न क्रियेत तर्हि तदनन्तरं ये 75 वर्षाणि सन्ति, यानि 75 वर्षाणि सन्ति तेषु अस्माभिः अवश्यं क्लेशः अनुभोक्तव्यः भवति। यदि आरम्भे विद्याभ्यासः क्रियते तर्हि अनन्तरम् अस्माभिः क्लेशः नैव अनुभोक्तव्यः। प्रथमतः एव विद्याभ्यासः यदध्येतव्यमासीत् तत्सर्वमपि अधीतम् इति कृत्वा अनन्तरं क्लेशस्य न कोऽपि अवकाशः। यदि प्रथमतः विद्याभ्यासः न क्रियेत अनन्तरं पुनः अस्माभिः क्लेशः अनुभोक्तव्यः भवति। अतः विद्याभ्यासः आरम्भे एव कर्तव्यः, तत्र विलम्बः न कर्तव्यः इति धिया प्रथमतः विद्याभ्यासः आरभ्यते। तत्र बहवः वदन्ति 25 वत्सरानन्तरं बहवः वदन्ति मया विद्याभ्यासः समापितः, मम विद्याभ्यासः सम्पन्नः, अवसितः मम विद्याभ्यासः इति वदन्ति। परन्तु विद्याभ्यासः नैव अवसितः, विद्याविशेषस्य अभ्यासः अवसितः। विद्यायाः अभ्यासस्तु कार्त्स्येन विद्याभ्यासस्तु केनापि कर्तुं न शक्यते। सर्वाः अपि विद्याः कोऽपि ज्ञातुमर्हति ईश्वरं विना। ईश्वराद् अन्यः कोऽपि सर्वा अपि विद्याः नैव ज्ञातुमर्हति। अस्माभिरुच्यते विद्याभ्यासः अवसितः मम इति, इत्युक्ते कश्चन विद्याविशेषस्य अभ्यासः मया कृतः, मम विद्याभ्यासः अवसितः इत्यस्य अयमर्थः भवति। वस्तुतस्तु शास्त्रेण किमुच्यते इत्युक्ते गतेऽपि वयसि ग्राह्या विद्या सर्वात्मना बुधैः यद्यपि स्यान्न फलदा सा अन्यजन्मनि इति। इत्युक्ते वार्धक्येऽपि विद्याभ्यासः कर्तव्य एव इति वस्तुतः शास्त्रं वदति। यतोहि विद्याभ्यासस्य समाप्तिः कदापि न भवति, तत्र विद्याः बह्व्यः सन्ति। अतः तस्मिन्नपि वयसि वार्धक्येऽपि विद्याभ्यासः कर्तव्य एव इति यदा शास्त्रम् उपदिशति तर्हि किं वक्तव्यं, बाल्ये अवश्यं विद्याभ्यासः कर्तव्यः इति। अतः तत्र यद्यपि वार्धक्ये विद्याभ्यासः क्रियते चेत् किं भवति, किं प्रयोजनं भवति इति केषाञ्चित् जिज्ञासा भवति। अयं प्रश्नः मनसि उद्भवति। बाल्ये विद्याभ्यासः क्रियते चेत् तदनन्तरं धनसम्पादनादिकं भवति इति वक्तुं शक्यं। तत्र वार्धक्ये विद्याभ्यासः क्रियते चेत् तेन किं प्रयोजनं भवति इति कैश्चित् प्रश्नः क्रियेत। तत्र शास्त्रेण एव समाधानम् उक्तं, यद्यपि स्यान्न फलदा तस्मिन् जन्मनि सा फलदा न भवेत्, यद्यपि फलदा सा अन्यजन्मनि। जन्मान्तरन्तु यावत्पर्यन्तम् अस्माभिः मोक्षः नैव अवाप्यते तावत्पर्यन्तम् अनिवार्यमेव, अन्यज्जन्म अवश्यं भवेदेव। तस्मिन् जन्मनि पूर्वजन्मनि अभ्यस्तायाः विद्यायाः प्रयोजनम् अस्माभिः अवाप्यते। कथं वक्तुं शक्यम् इत्युक्ते तत्र लोके कांश्चन माणवकान् वयं पश्यामः, तेषु बाल्ये एव असाधारणप्रतिभा दृश्यते। तत्र गणनादिविषये गानादिविषये असाधारण्यं वैदुष्यं दृश्यते। अन्यैस्तु दीर्घेण कालेन अभ्यासेन तादृशं वैदुष्यम् अवाप्यते। कैश्चित्तु माणवकैः अल्पे एव वयसि महद्वैदुष्यम् अवाप्यते। एतादृशं वैदुष्यम् अवाप्तुम् अभ्यासः तैः कदा कृतः इति वक्तव्यं। यतोहि अभ्यासं विना वैदुष्यं तु न भवितुमर्हति। तैः अभ्यासं विनापि वैदुष्यम् अवाप्तम् इति तु नैव वक्तुं शक्यते। अभ्यासं विना वैदुष्यं कदापि अस्माभिः अवाप्तुं न शक्यते। तैः कदा वैदुष्यम् अवाप्तं, कदा अभ्यासः कृतः इति चेत् अतीते जन्मनि तैः सम्यक् विद्याभ्यासः कृतः। अतः अस्मिन् जन्मनि
तावान् विद्याभ्यासः नापेक्षितः। अतीते जन्मनि यावान् विद्याभ्यासः कृतः, यावान् परिश्रमः कृतः, तावन्तं परिश्रमं विनापि अस्मिन् जन्मनि स संस्कारः उद्बुद्धो भवति। पूर्वजन्मसंस्कारः तेन अस्मिन् जन्मनि बाल्येपि महद्वैदुष्यं बहुषु दृश्यते। अतः अतीते जन्मनि कृतायाः विद्यायाः अभ्यासः आगामि जन्मन्यपि उपयुक्तः भवेदेव इति शास्त्रेण उपदिश्यमानं वर्तते। अतः यदा वार्धक्येपि विद्याभ्यासः अवश्यं कर्तव्य एव इति शास्त्रेण उच्यते, तर्हि किं वक्तव्यं बाल्ये अवश्यं विद्याभ्यासः कर्तव्यः इति। अतः सम्यक्तया विद्याभ्यासः अवश्यं कर्तव्यः। समाहितचित्तैः सर्वैरपि विद्यार्थिभिः विद्याभ्यासः कर्तव्यः। अन्यथा अभ्यासे क्रियमाणेपि वैदुष्यम् अस्माभिः नैव प्राप्तुं शक्येत। यतोहि मनस्समाधानस्य अभावात्। मनस्समाधानपूर्वकं विद्याभ्यासः यदा क्रियते तदानीं सः विद्याभ्यासः फलेग्रही भवति। तत्र विद्याभ्यासः कथं कर्तव्यः इति चेत् तत्र शङ्करदिग्विजये कश्चन श्लोकः अस्ति। अयं श्लोकः जगद्गुरु श्रीमद् आदिशङ्करभगवत्पादाचार्याणां विद्याभ्यासप्रकारं बोधयन् अस्ति अयं श्लोकः। तेषां विद्याभ्यासप्रकारः कथमासीत् इति अयं श्लोकः बोधयति। तत्र अयं श्लोकः वर्तते। अजनि दुःखकरो न गुरो रसौ श्रवणतः सकृदेव परिग्रही सह निपाठजनस्य गुरुस्वयं स च पपाठ ततो गुरुणा विना इति। भगवत्पादाः यदा गुरुकुले अध्ययनं कुर्वाणाः आसन् तदानीम् अजनि दुःखकरो न गुरो रसौ, सः ते कदापि गुरोः दुःखं नैव अजनयन् इति। इत्युक्ते अनेन किमुच्यते? गुरोः दुःखं नैव अजनयन् इत्यत्र को विशेषः? छात्रः गुरोः दुःखं जनयति वा? यदि कश्चित् लोके छात्राः गुरोः दुःखं जनयन्ति चेत् तर्हि भगवत्पादाः गुरोः दुःखं नैव अजनयन् इति कृत्वा अयम् उत्कर्षः भवितुमर्हति। परन्तु लोके छात्राः गुरोः दुःखं जनयन्ति वा इति चेत् जनयन्ति केचित् छात्राः। कथं? गुरुणा उपदिश्यमाने विषये अश्रद्धधानाः ये छात्राः भवन्ति ते अवश्यं गुरोः दुःखं जनयन्त्येव। गुरुणा सन्मार्गः यदा उपदिष्टः तं मार्गम् अननुसरन् शिष्यः गुरोः अवश्यं दुःखं जनयत्येव। अतः अपि च यदा गुरुः बहुवारम् उपदिशति, तत्त्वं बहुवारं शिष्याय उपदिशति, तदानीं गुरुणा उपदिश्यमाने तत्त्वे असमाहितचित्तः गुरोः अवश्यं दुःखं जनयत्येव। तादृशाः छात्राः भवन्ति, बहुत्र तादृशाः छात्राः भवन्ति। गुरुणा किञ्चित् उपदिश्यते, अस्य अवधानं तु अन्यत्र वर्तते। यदुच्यते तत्र अनेन अवधानं न दीयते। अपि च सः किं वदति इत्युक्ते गुरुणा सर्वदा यत्किञ्चिदपि उपदिश्येत इव तत्सर्वमपि श्रोतव्यमिति नास्ति। तेषाम् इदमेव कार्यं सर्वदा यदा कदाचित् मां पश्यन्ति ते किञ्चित् उपदिशन्ति, माम् आहूय किञ्चित् उपदिशन्ति, त्वया एवं वर्तितव्यं, त्वया एवं वर्तितव्यम्, एवं करणीयम् इत्युपदिशन्ति इति शिष्याः चिन्तयन्ति मनसि। तथापि गुरुणा यद् तत्त्वम् उपदिश्यते तत्र यद्यवधानं शिष्यैः न दीयेत तादृशाः शिष्याः गुरोः दुःखं जनयन्त्येव। अतः गुरोः दुःखजनकाः अपि शिष्याः भवन्ति केचन। भगवत्पादास्तु तथा न अकार्षुः, ते गुरोः दुःखं कदापि न अजनयन्। अतः तत्र उक्तम् अजनि दुःखकरो न गुरो रसौ। अनन्तरम् उक्तं श्रवणतः सकृदेव परिग्रही। गुरुणा यद्यदुपदिश्यते तत्सर्वमपि सकृच्छ्रवणमात्रेण गृहीत्वा बुद्धौ ते स्थापयन्तः आसन्।
सकृदुपदिश्यते चेत् सकृदुपदेश एव पर्याप्तः आसीत्। तत्र कैश्चिदेवं प्रश्नः क्रियेत, भगवत्पादानाम् असाधारणं वैदुष्यम्, अतः तेषां कृते सकृदुपदेशः पर्याप्तः, अस्माभिरपि तथा कर्तव्यम् इत्युक्ते अस्माकं सकृदुपदेशः न पर्याप्तः, बहुवारम् उपदेशः अपेक्षितः, तथा सर्वैरपि वर्तितव्यम् इति विधीयते चेत्, विधानं क्रियते चेत् केन तथा वर्तितुं शक्येत? तेषां ते तु ईश्वरावताराः, ईश्वरावतारभूताः सन्ति, तेषां वैदुष्यम् असाधारणं भवति, तेषां प्रतिभा कीदृशी भवति इति अस्माभिः ऊहितुमपि न शक्यते। अतः तेषां तु सकृच्छ्रवणमात्रेण एव विषयग्रहणं भवति, अस्माकं तथा न भवितुमर्हति खलु इति केषाञ्चिन् मनसि प्रश्नः भवति। अतः तद्रीत्या सर्वैरपि छात्रैर्वर्तितव्यम् इत्युपदेशः क्रियते चेत् अयम् उपदेशः कथं फले ग्रहिर्भवति इति भवति केषाञ्चिन् मनसि प्रश्नः। तथापि अनेन अस्माभिः किम् अवगन्तव्यं? श्रवणतः सकृदेव परिग्रही इत्यनेन अस्माभिः किम् अवगन्तव्यमस्ति इत्युक्ते, अस्माकं यदवधानं वर्तते तत् गुरुणा उपदिश्यमाने विषये एव भवेत्, अन्यत्र कुत्रापि अस्माकं मनः नैव प्रसरेत् इत्येव अस्य अस्माद्वचनात् अस्माभिः ग्राह्यमस्ति। अयं विषयः अस्माभिः ग्राह्यः, यतोहि कश्चन प्रतिभावानपि अवहितः न भवति चेत्, समाहितचित्तः न भवति चेत्, अवधानशून्यः यदि भवति चेत् तर्हि बहुवारम् उपदेशे क्रियमाणेपि तेन विषयस्य ग्रहणं कर्तुं न शक्येत। सः अत्यन्तं सूक्ष्मबुद्धिः वर्तते कश्चन छात्रः, तथापि गुरुणा उपदिश्यमाने विषये तस्य श्रद्धा नास्ति चेत्, अवधानं नास्ति चेत् सः बहुवारम् उपदिष्टोपि विषयं ग्रहीतुम् असमर्थ एव भवेत्। अतः अस्माद्वाक्याद् अस्माभिः किम् अवगन्तव्यम् इत्युक्ते, गुरुणा उपदिश्यमाने विषये अवहितैर्भाव्यम्। तदानीम् अवधानमस्ति चेत् कैश्चित् छात्रैः सकृच्छ्रवणमात्रेण तस्य विषयस्य ग्रहणं कर्तुं शक्येत, कैश्चित् छात्रैः द्विवारं वा त्रिवारं वा पञ्चवारं वा तत्तद्विषयाणाम् उपदेशेन ग्रहणं कर्तुं शक्येत। अतः गुरुणा प्रतिपाद्यमाने विषये अस्माभिः अवहितैर्भाव्यम् इत्ययम् अंशः अस्माद्वाक्यात् ग्राह्यः। अस्माभिः सर्वैरपि एकसन्धाग्राहिभिर्भवितव्यम् इति तथा नियमः कर्तुं न शक्यते, योग्यतायाः विचित्रत्वात्। मनुष्याणां छात्राणां सर्वेषामपि योग्यता एकविधैव भवति इति वक्तुं न शक्यते, समाना भवति इति वक्तुं न शक्यते। योग्यतायाः वैचित्र्यं भवति। तथापि योग्यतायाः वैचित्र्येपि अस्माकम् अवधानं गुरुणा उपदिश्यमाने विषये भवेत् चेत् तदानीम् एकवारं वा द्विवारं वा त्रिवारं वा यावत्यः आवृत्तयः अपेक्षिताः सन्ति तावतीभिः आवृत्तिभिः अस्माभिः गुरुणा उपदिश्यमानः विषयः ग्रहीतुं शक्येत। अतः अस्माभिः अवहितैर्भाव्यम् इति अस्माद्वाक्यात् अस्माभिरवगन्तव्यम्। अतः श्रवणतः सकृदेव परिग्रही इत्युक्तम्। अनन्तरमुक्तं सहनिपाठजनस्य गुरुस्वयम् इति। ये सहपाठिनः आसन् तेषां सर्वेषामपि भगवत्पादा एव गुरवः आसन् इति। इत्युक्ते यदा तेषां सहपाठिजनानाम् अध्येयांशे संशयाः उत्पद्यन्ते स्म, तदानीं ते सर्वेपि संशयानां निवृत्त्यर्थम् अध्यापकस्य सकाशम् अगत्वा भगवत्पादानां सकाशं गत्वा तेषां सन्देहानां परिहारान् प्राप्नुवन्तः आसन्। वस्तुतः शिष्याणां ये संशयाः भवन्ति तेषां परिहारं कः करोति? अध्यापकः करोति। अध्यापकेन कर्तव्यः। अध्यापकेन कर्तव्यः इति कुतः? अध्यापकेनैव कर्तव्यः इति नियमो नास्ति। अध्यापकेन क्रियते इति कथम् उच्यते इत्युक्ते तादृशं सामर्थ्यं तस्यैव भवेदिति कृत्वा एवम् उच्यते। तथापि यदि कस्यचित् विद्यार्थिने एव तादृशं सामर्थ्यं भवति तर्हि तस्मादेव परिहाराः सन्देहानां परिहाराः अस्माभिः प्राप्तुं शक्यन्ते। अत्रापि तथैव स्थितिः आसीत्।
गुरोः यत् सामर्थ्यमासीत् ततोप्यधिकं सामर्थ्यं तेषां भगवत्पादानाम् आसीत्। अतः शास्त्रेषु ये विषयाः उपदिष्टाः सन्ति तेषां यदि शिष्याः संशयरते तदानीं तेषां संशयानां परिहारं तेभ्य एव ते लभन्ते स्म इत्यपि तथा सन्दर्भः वर्णितः वर्तते। इत्युक्ते अध्ययनकाले एव यदि अस्माभिः सम्यक्तया विषयस्य चिन्तनादिकं क्रियेत तर्हि तादृशं सामर्थ्यम् अस्माकमपि भवेदेव। अध्ययनकाले एतत् सर्वम् एतादृशं सामर्थ्यं केषाञ्चित्तु स्वतः भवति, स्वभावतः भवति। कैश्चित्तु एतादृशं सामर्थ्यं परिश्रमेण अवाप्तव्यं भवति। परिश्रमेण ईदृशं सामर्थ्यम् अस्माभिः प्राप्यते चेत् तदानीं सहनिपाठजनस्य ये सन्देहाः भवन्ति तान् परिहर्तुं वयमपि समर्थाः भवेम। अतः तादृशं सामर्थ्यं परिश्रमेण अस्माभिः अवाप्तव्यं भवति। अत्र अवश्यं परिश्रमः अपेक्षितः। परिश्रमं विना शास्त्रेषु वैदुष्यं न भवितुम् अर्हति। अत एव तत्र विद्यारण्यश्रीचरणैः कश्चन श्लोकः दर्शितो वर्तते। तच्चिन्तनं तत्कथनम् अन्योन्यं तत्प्रबोधनम् एतदेकपरत्वञ्च ब्रह्माभ्यासं विदुर्बुधाः इति। ब्रह्माभ्यासः कथं कर्तव्यः? प्रथमतः तच्चिन्तनं, ब्रह्मविचारः प्रथमतः कर्तव्यः। गुरुणा यत् तत्त्वम् उपदिष्टमस्ति तस्य बहुवारं चिन्तनं कर्तव्यम्। अनन्तरं तत्कथनं, तत्र बहुधा चिन्तनं क्रियते चेत् यो विषयः अस्माभिः ज्ञातः सः बुद्धावेव भवेत्। तत्र केषाञ्चित् विद्यार्थिनाम् इयं स्थितिः भवति। ते प्रथमतः परीक्षाकाले ते प्रथमतः सम्यक्तया अध्ययनं कुर्वन्ति, अहोरात्रम् उपविश्य महता परिश्रमेण अध्ययनं कुर्वन्ति। परन्तु यदा परीक्षायाः गृहं प्रविशन्ति तदानीं यथा मेघमण्डलेन सूर्यबिम्बस्य आच्छादनं भवति तदा भयादिना तेषां बुद्धेः आच्छादनं भवति। सर्वमपि अधीतमेव, सर्वमपि विषयं ते जानन्त्येव, परन्तु यदा तत्र परीक्षागृहं प्रविशन्ति, परीक्षायाः तत्र लेखनार्थम् उपविशन्ति, ततः प्रभृति सर्वमपि विस्मृतं भवति। तदानीं पुनः स्मृतिः कदा लभ्यते तैः? ततः बहिरागमनानन्तरं स्मृतिः लभ्यते। यदा स्मृतिः अवाप्तव्या भवति तदानीं तु स्मृतिः नैव अवाप्यते। यदा नापेक्षिता तदानीं स्मृतिः भवति विद्यार्थिनां। बहूनां विद्यार्थिनां तथा भवति। इदं कुतः इत्युक्ते सर्वैरपि अध्ययनं क्रियते, तथापि तदनन्तरं किं कर्तव्यम्? अध्ययनं कृत्वा चिन्तनं कृत्वा तत्रत्यः विषयः बुद्धौ स्थाप्यते। तथापि तत् कथनावसरे कथनं वा इत्युक्ते गुरुणा ग्रन्थेषु विद्यमानाः विषयाः उपदिश्यन्ते, स्वीयवाक्यैः गुरुणा विषयाः उपदिश्यन्ते। ते च विषयाः अस्माभिः गृहीत्वा बुद्धौ धार्यन्ते। तदनन्तरं तेषां विषयाणां प्रतिपादनम् अस्माभिः कर्तव्यं। न मया सम्यक् ज्ञातं सर्वं, तेन अध्यापकेन यद्यद् उपदिष्टं तत् सर्वमपि अहम् अवागमम् अहं सर्वमपि जानामि इत्युच्यते कैश्चित्। सम्यक् सर्वमपि त्वं जानासि, अत्र संशयो नास्ति, परन्तु ज्ञानमात्रं नापेक्षितं, तत् कथनाभ्यासोऽपि कर्तव्यः। यत् तत्त्वम् अस्माभिर्ज्ञातमस्ति तदेव तत्त्वम् अस्माभिः स्वीयवाक्यैः प्रतिपादनीयं भवति। एवं रीत्या तदर्थं पार्थक्येन कश्चन अभ्यासः अपेक्षितो भवति। अतिरिक्तः तत्र विषयस्य परिज्ञानार्थं यः परिश्रमः भवति ततोप्यतिरिक्त एव कश्चन परिश्रमः अपेक्षितो भवति विषयप्रतिपादनं कर्तुं। कदाचित् विषयप्रतिपादने क्लेशः भवति, तदानीम् अस्माभिः किं कर्तव्यं? यो विषयः प्रतिपादनीयः अस्ति स सर्वोऽपि विषयः लेखनीयः। प्रथमतः कस्मिंश्चित् पत्रे तत् सर्वमपि संस्थाप्य तत् पत्रं पुनः पुनः अवलोक्यते चेत् अस्माभिः किं वक्तव्यं, कथं वक्तव्यम्, अस्माभिः येन प्रकारेण विषयस्य प्रतिपादनं क्रियते स प्रकारः समीचीनो वा न वा इत्येतत् सर्वमपि अस्माभिः ज्ञातुं शक्यते। यदि अस्मत् प्रतिपादने दोषाः भवन्ति अथवा न्यूनता भवति
तदानीं तेषां दोषाणां वा न्यूनतायाः वा परिहारः अस्माभिः कर्तुं शक्येत। अतः तत् कथनम् इत्यपि पार्थक्येन उक्तं। तच्चिन्तनं, चिन्तनेन अस्माभिः विषयस्य ज्ञानं भवति, ज्ञानम् अवाप्तं भवति अस्माभिः। तदनन्तरं पार्थक्येन तत् कथनं ज्ञातस्य विषयस्य स्वीयैः अन्योनातिरिक्तैः वचोभिः प्रतिपादनं कर्तव्यम् इति तस्य वाक्यस्य अर्थः। तच्चिन्तनं तत् कथनं। तत्रापि केषाञ्चित् इयं स्थितिः भवति। पुनः केचन सम्यक् विद्याभ्यासं कुर्वन्ति, विषयं सम्यक् अवगच्छन्ति, प्रतिपादनमपि सम्यक् कुर्वन्ति। तथापि यदा जनानां पुरतः प्रतिपादनावसरः प्राप्तः तदानीं पुनः क्लेशः तैः अनुभूयते। ते एवं चिन्तयन्ति, मया प्रकोष्ठे उपविश्य सर्वोपि विषयः प्रतिपादितः आसीत्, मया बहुवारं प्रतिपादितः अस्ति अयं विषयः स्वीयैः वाक्यैः, मया पत्रेपि तत्सर्वमपि विलिख्य तत्सर्वमपि बहुवारम् अवलोकितं वर्तते, सम्यक् अभ्यासः कथनाभ्यासोपि मया सम्यक् कृतः। तथापि यदा जनानां पुरतः ते उपविशन्ति, ते कथनार्थम् आरभन्ते, तदानीं पुनः क्लेशो भवति। पुनः तानि वाक्यानि तत् यथा परीक्षागृहे यादृशी स्थितिः भवति, सैव स्थितिः कदाचित् अत्र भवति। कुतः इत्युक्ते कथनाभ्यासः कृतः, परन्तु अन्यान् प्रत्यपि कथनाभ्यासः कर्तव्यः। अस्माभिः यद् ज्ञातं तत् एकाकिभिः अस्माभिः रहसि उपविश्य अस्माभिः तत्सर्वमपि उपपादितमस्ति, परन्तु जनानां पुरतः तस्य प्रतिपादनार्थं पार्थक्येन परिश्रमः अपेक्षितो भवति। अतः तत्र किमुक्तम्, अन्योन्यं तत्प्रबोधनम् इत्युक्तं। तदर्थं किं कर्तव्यम् इत्युक्ते, ये सहपाठिनः भवन्ति तैः साकं विचारः कर्तव्यः। तत्र पाठनकाले सर्वैरपि छात्रैः सर्वेपि विषयाः ज्ञाता एव भवन्ति इति नैव वक्तुं शक्यते, पूर्वोक्तरीत्या योग्यतायाः विचित्रत्वात्। कैश्चित् छात्रैः केचन अंशाः गृह्यन्ते, कैश्चित् छात्रैः केचन अंशाः त्यज्यन्ते। मया के विषयास्त्यक्ताः, के गृहीताः इत्येतत् सर्वमपि यदा छात्रान्तरेण सह सहपाठिना सह उपविश्य तद्विषये चिन्तनादिकं क्रियते, तदानीं अस्माभिः ये विषयाः न ज्ञाताः अथवा अन्यथा ज्ञाताः सन्ति, यतोहि सर्वैरपि अन्यथा, सर्वेषामपि अन्यथा ज्ञानमेव भवति इति नैव वक्तुं शक्यते। कश्चन विषयः अध्यापकेन प्रतिपादितः अस्माभिः अन्यथापि गृहीतो भवेत्। अतः यदा छात्रान्तरेण सह उपविश्य अस्माभिः चर्चादिकं क्रियते, तदानीम् इत्युक्ते अस्माभिः यद्यद् ज्ञातमस्ति तत्सर्वमपि अन्यस्मै ख्यापनीयम्, अन्यः यत्सर्वं जानाति तत्सर्वमपि तन्मुखात् श्रोतव्यम्। इदमेव अन्योन्यं तत्प्रबोधनम् इत्यस्य अर्थः। एवं रीत्या क्रियते चेत् अस्माभिरज्ञाताः विषयाः तेन उच्यमानाः ज्ञातुं शक्यन्ते अस्माभिः। एवं तेन अज्ञाताः विषयाः अस्माभिः तं प्रति प्रतिपाद्यमानाः ये विषयाः भवन्ति ते विषयाः तेन ज्ञातुं शक्यन्ते। एवं रीत्या अन्योन्यं तत्प्रबोधनम् इत्यंशोऽपि तत्र अत्यन्तम् अपेक्षितः। एवं रीत्या अस्माभिः यद् ज्ञातं तद् अन्यैः साकम् उपविश्य स्वीयवाक्यैः प्रतिपादनं क्रियते चेत् तदानीम् एवं रीत्या परिश्रमः यदि अस्माभिः क्रियेत तदानीं तत्र विद्याभ्यासस्य दार्ढ्यम् अस्माकं भवति। अतः अन्योन्यं तत्प्रबोधनम् इत्युक्तम्। अनन्तरम् उक्तम् एतदेकपरत्वञ्च, एतदेकतानत्वं। मया विद्याभ्यासः कर्तव्यः, विद्याभ्यासं कर्तुम् अहमत्र आगतः, अतः तदतिरिक्तः कोऽपि विषयः मया न चिन्त्यते, केवलं मया विद्याभ्यास एव क्रियते इति दार्ढ्येन सङ्कल्पः कर्तव्यः मनसि। यत्किमपि भवतु मया तद्विषये अवधानं न दीयते, अत्रैव मया अवधानं दीयते इति एवं रीत्या मनसि कश्चन दृढः सङ्कल्पो विधेयः। यत्किमपि भवतु मया विद्याभ्यासः अवश्यं कर्तव्यः। यत्किञ्चित् द्रष्टव्यमस्ति, यत्किञ्चित् ज्ञातव्यमस्ति, अन्यत् किमपि तत्सर्वमपि विद्याभ्यासानन्तरं मया ज्ञायते। यतोहि विद्याभ्यासकरणेन तादृशं सामर्थ्यम् अस्माकं भवति, येन सामर्थ्येन अस्मिन् प्रपञ्चे यङ्कमपि विषयम् अतिगम्भीरमपि
वयम् अनायासेन ज्ञातुं शक्नुमः। तादृशं सामर्थ्यं विद्याभ्यास एव अस्मभ्यं प्रददाति। अतः मया केवलं विद्याभ्यास एव क्रियते चेत् तद् लौकिकाः विषयाः कदा ज्ञातव्याः, कथं ज्ञातव्याः इति चिन्ता नैव कार्या। यतोहि लौकिकानां विषयाणां ज्ञानं तु भवेदेव, परन्तु विद्याभ्यासः न सुलभः। अतः विद्याभ्यासे एव अस्माभिः अवधानं दातव्यं। तदानीमेव अस्माभिः वैदुष्यम् अवाप्तुं शक्यते, विवेकोऽपि अवाप्तुं शक्यते। यतोहि तत्र विद्याभ्यासः, ग्रन्थानाम् अध्ययनं, पाण्डित्यं न पर्याप्तं। तत्रापि वस्तुतः पाण्डित्यं तत्र भगवत्पादाचार्यैः स्वग्रन्थे कुत्रचित् प्रथमतः एवं प्रश्नः कृतः, कः पण्डितः इति। अस्मिन् प्रपञ्चे पण्डितः कः भवति इति प्रथमतः प्रश्नः कृतः। तत्र किं समाधानं वक्तव्यं? पण्डितः कः भवति? येन शास्त्राभ्यासः कृतः स एव पण्डितः इति प्रायः सर्वैरप्युच्यते। परन्तु भगवत्पादैः तथा नोक्तं। तैः किमुक्तं? कः पण्डितः इति प्रश्नं विधाय विवेकी इत्युत्तरं दत्तं। केवलं शास्त्राभ्यासमात्रेण पण्डितः कोऽपि न भवितुमर्हति, किन्तु अभ्यासात् यो विवेकः लभ्यते तद्विशिष्ट एव पण्डितः भवितुमर्हति। यतोहि केचन लोके कृतविद्याभ्यासा अपि अविवेकिनः दृश्यन्ते, भवन्ति कुत्रचित् लोके। तैः विद्याभ्यासस्तु सम्यक् कृतः, शास्त्राध्ययनं तु सम्यक् कृतं, परन्तु शास्त्रे उक्तं कमपि विचारं ते नैव अनुतिष्ठन्ति। शास्त्रोक्ताः बहवः विचाराः सन्ति, परन्तु ते नानुतिष्ठन्ति। किं भो, भवद्भिः शास्त्रम् अधीतं खलु, परन्तु शास्त्रोक्तं कुतः भवान् नानुतिष्ठति इत्युक्ते शास्त्रोक्ताः सर्वेपि विषयाः अन्यस्मै ख्यापयितुमेव, न स्वयम् अनुष्ठातुं। तैः प्रवचनादिकं तु सम्यक् क्रियते, तत्र दीर्घकालं प्रवचनादिकं क्रियते, परन्तु स्वयं तु अनुष्ठानेन व्यापृताः भवन्ति। तादृशाः केचन भवन्ति। अतः ते सर्वेपि अधीतशास्त्राः भवन्ति, अधीतग्रन्थाः भवन्ति, अधीतबहुग्रन्थाः भवन्ति, तथापि वस्तुतः पण्डितशब्दव्यपदेश्याः भवन्ति वा न वा इति चेत् विवेकिनः सन्ति चेदेव पण्डितशब्दव्यपदेश्याः भवन्ति। अतः भगवत्पादैस्तथा उक्तं, कः पण्डितः? विवेकी। मया शास्त्राध्ययनं कृतं, शास्त्रे एवं त्वया कर्तव्यम्, एवं न कर्तव्यम् इत्युक्तं। कर्तव्याकर्तव्यविभागः शास्त्रे कृतः, अतः मया एवमेव वर्तितव्यम्, एवं न वर्तितव्यम्। यथा रामवद्वर्तितव्यं, रावणवन्न वर्तितव्यं, युधिष्ठिरवद्वर्तितव्यं, दुर्योधनवत् न वर्तितव्यम् इति दृढं ज्ञानं यद्भवति तदेव विवेकः इत्युच्यते। एतादृशविवेकोऽप्यपेक्षितः, तत्पुरस्सरम् आचरणमप्यपेक्षितं। स एव पण्डितशब्दव्यपदेशभाग् भवति इति भगवत्पादाचार्याणाम् आशयः। अतएव तैः तथा उक्तं, कः पण्डितो विवेकी इति। अतः तादृशः विवेकः अस्माभिः अवाप्तव्यश्चेत् एवं रीत्या तच्चिन्तनं, तत्कथनम्, अन्योन्यं तत्प्रबोधनम्, एतदेकपरत्वञ्च इति तैः यः मार्गः दर्शितो वर्तते तदनुसारेण अस्माभिः विद्याभ्यासः, शास्त्राभ्यासः कर्तव्यः। तत्र अस्मद्गुरुचरणैः यदा अस्माकं न्यायशास्त्रपाठः आरब्धः आसीत् तदानीं प्रथमतः तैरुक्तं, तच्चिन्तनं, तत्कथनम्, अन्योन्यं तत्प्रबोधनम्, एतदेकपरत्वञ्च ब्रह्माभ्यासं विदुर्बुधाः इति यद्यप्युक्तं, तद्वत् तर्काभ्यासं विदुर्बुधाः इत्यपि वक्तव्यं। तर्काभ्यासोऽपि तथैव कृतः, केवलं ब्रह्माभ्यासः खलु तैरुक्तः। अतः यः ब्रह्माभ्यासं चिकीर्षति सः तथा भवेत्। अस्माभिस्तु ब्रह्माभ्यासः न क्रियते, अस्माभिः व्याकरणस्य वा न्यायस्य वा मीमांसाया वा अध्ययनं क्रियते, साहित्यस्य वा अध्ययनं क्रियते। अतः नायं ब्रह्माभ्यासः। अतः अस्माभिः तथा वर्तितव्यमेव इति कः नियमः इति वक्तुं न शक्यते। तत्र तर्काभ्यासं विदुर्बुधाः, शास्त्राभ्यासं विदुर्बुधाः इति तैः उपदिष्टमासीत् तत्काले आरम्भकाले। अतः त्वया तथैव अध्ययनं कर्तव्यमिति तैः उपदिष्टमासीत्। अतः एवं रीत्या विद्याभ्यासः क्रियते चेत् तदानीम् अयं विद्याभ्यासः फले ग्रही भवति। अतः तत्र भगवत्पादाचार्याणां विद्याभ्यासः तथा वर्णितः। सः निपाठजनस्य गुरुस्वयं
अनन्तरमुक्तं स च पपाठ ततो गुरुणा विना इति। केचन ग्रन्थाः गुरुणा पाठ्यन्ते, सर्वेपि विषयाः गुरुणैव वक्तव्याः इति नास्ति नियमः। ये मुख्याः विषयाः भवन्ति ते गुरुणा उपदिश्यन्ते, अन्ये सर्वेपि विषयाः अस्माभिरेव प्रयत्नपुरस्सरम् अवगन्तव्याः भवन्ति, अस्मद्बुद्ध्या अवगन्तव्याः भवन्ति। यदि तादृशं सामर्थ्यम् अस्माकं नास्ति तर्हि अस्माभिरेव गुरुः प्रष्टव्यः। गुरोः सकाशे अस्मदीया जिज्ञासा प्रकटीकर्तव्या, तदानीं गुरुः तान् विषयान् उपदिशति। अतः तत्र उक्तं स च पपाठ ततो गुरुणा विना। केषाञ्चित् ग्रन्थानाम् अध्यापन अनन्तरं तेषां ग्रन्थानाम् अध्ययनेन यत् प्रयोजनम् अस्माभिरवाप्तव्यमस्ति तादृशं प्रयोजनम् अवाप्य, तादृशं सामर्थ्यं च अवाप्य, तदनन्तरं तेन सामर्थ्येन अन्येषामपि ग्रन्थानां स्वयमेव अध्ययनं कर्तव्यं। तथापि सम्यक् विषयग्रहणमपि कर्तव्यम्, अन्यथा ग्रहणादिकं न कर्तव्यम्। इत्युक्ते अधुना अध्यापनसम्प्रदाये तत्तच्छास्त्रेषु सर्वेपि ग्रन्थाः न सन्ति, सर्वेपि ग्रन्थाः नैव पाठ्यन्ते। इदानीं व्याकरणशास्त्रे वा मीमांसायां वा वेदान्ते वा न्याये वा यावन्तः ग्रन्थाः सन्ति ते सर्वेपि न पाठ्यन्ते, केचन ग्रन्थाः पाठ्यन्ते। इत्युक्ते येषां ग्रन्थानाम् अध्ययने कृते सति प्रायः तत्तच्छास्त्रीयाः सर्वेपि विषयाः ज्ञाता भवन्ति, प्रायः तादृशाः एव ग्रन्थाः पाठ्यन्ते। अन्येषां ग्रन्थानाम् अध्ययनम् अस्माभिः अधीतग्रन्थ तत्र पूर्वं येषां ग्रन्थानाम् अध्ययनं कृतं तेन यत् सामर्थ्यम् अस्माभिरवाप्तं तत् सामर्थ्येन अस्माभिरेव अन्यासां ग्रन्थानाम् अध्ययनं कर्तव्यं भवति। अतः स च पपाठ ततो गुरुणा विना इति तत्र उपदेशः कृतो वर्तते। एवं रीत्या सर्वैरपि छात्रैः विद्याभ्यासः कर्तव्यः, तदानीमेव अस्मदीयः अभ्यासः फलेग्रही भवति, तदानीं वयं सर्वेपि तत्र धन्याः भवेम। अतः एवं रीत्या विद्याभ्यासः अवश्यं कर्तव्यः। विद्याभ्यासे एव अस्माभिः अवधानं दातव्यं, यतोहि अस्मिन् काले विद्यार्थिनां चित्तविक्षेपकाः बहवः विषयाः सन्ति अस्मिन् प्रपञ्चे। तेषां चित्तविक्षेपकाणां विषयाः प्रत्यहं वर्धमानाः अपि सन्ति। अतः तेषां विक्षेपकाणां परित्यागः अस्माभिः कर्तव्यः, प्रयत्नपूर्वकं परित्यागः अस्माभिः कर्तव्यः। ये च चित्तविक्षेपकाः सन्ति तेभ्यः वयं दूरे भवामः इति सङ्कल्पं कृत्वा विशेषतः विद्याभ्यासः कर्तव्यः। यतोहि तथा क्रियते चेदेव अस्माकं जीवनं सफलं भवति। तत्र अधुना अस्मद्देशे शास्त्राणां संस्कृतभाषायाश्च अध्ययनम् अत्यन्तम् आवश्यकं वर्तते। ये संस्कृते शास्त्रेषु वा अधीतिनः सन्ति तेषाम् आवश्यकता वर्तते। तैः सर्वैरपि अस्मच्छास्त्रेषु विद्यमानाः विषयाः सम्यक् ज्ञातव्याः। अस्माकं सनातनधर्मस्य ये प्रमाणभूताः वेदशास्त्रादिग्रन्थाः सन्ति तेषां वस्तुतः किं प्रतिपादितमस्ति इत्येतत् सम्यक् अस्माभिः ज्ञातव्यं भवति। यतोहि अस्मिन् काले केचन जनाः किं कुर्वन्ति इत्युक्ते अस्मदीयान् ग्रन्थान् अधीत्य, तत्रापि लेशतः अस्मदीयग्रन्थान् अधीत्य ईशज्ञानम् अवाप्य जनान् अमार्गे गमयन्ति। जनान् बहवः प्रतारकाः सन्ति, बहवः पामरजनान् प्रतारयन्ति बहवो जनाः। यथा कश्चन दृष्टान्तः भवति। कश्चित् सः किं वदति इत्युक्ते सनातनधर्मसम्प्रदाये भगवतः मूर्तिपूजा क्रियते। इयं मूर्तिपूजा शास्त्रविरुद्धा वेदविरुद्धा इति सः वदति। तत्र वेदविरुद्धा इत्यत्र सः किं प्रमाणं दर्शयति इत्युक्ते श्वेताश्वतरोपनिषदि
न तस्य प्रतिमास्ति इति एकं वाक्यं वर्तते। श्वेताश्वतरोपनिषदि वर्तते इदं वाक्यं, न तस्य प्रतिमा अस्ति, तस्य भगवतः, तस्य इत्युक्ते भगवतः एव प्रकरणमिदम्, अतः तस्य भगवतः प्रतिमा नास्ति। प्रतिमा इत्युक्ते मूर्तिः इत्येव खलु, तथैव खलु प्रतिमाशब्दस्य अर्थः वक्तव्यः। भगवतः प्रतिमा नास्ति, अतः भगवतः प्रतिमा नास्ति इति यदा उपनिषदा बोध्यते, स्पष्टम् उपदिश्यते, तर्हि प्रतिमायाः स्थापनं कृत्वा भगवदायतनं निर्माप्य प्रतिमायाः पूजादिकं यत् क्रियते तत्सर्वमपि शास्त्रविरुद्धमेव खलु। अतः सः वदति एवं रीत्या, स च न अस्मद्धर्मानुयायी। एवं रीत्या केचन भवन्ति तत्र ते सर्वेपि न अस्मद्धर्मानुयायिनः। ते किं कुर्वन्ति इत्युक्ते ये सनातनधर्मानुयायिनः भवन्ति तान् प्रति एवं वदन्ति ते सर्वेपि। एवं रीत्या तेषु सर्वेष्वपि भ्रमं जनयन्ति। वस्तुतः तत्र न तत्र प्रतिमा अस्ति इति वाक्ये प्रतिमाशब्दस्य कः अर्थः? उपमा इत्यर्थः। भगवतः उपमा नास्ति, तत्सदृशः कोऽपि नास्ति इत्येव तस्य वाक्यस्य अर्थः। तस्याः उपनिषदः यानि व्याख्यानानि सन्ति तेषु सर्वेष्वपि प्रतिमा इत्यस्य उपमा तत्सदृशो नास्ति इत्यर्थः इत्येव सर्वेष्वपि व्याख्यानेषु दृश्यते। सर्वैरपि व्याख्यातृभिः एवमेव व्याख्यानं तत्र कृतं वर्तते। परन्तु सः किं करोति? न तस्य प्रतिमा अस्ति। प्रतिमाशब्दस्य लोके विग्रहः इत्यर्थः प्रसिद्धः अस्ति। तादृशमर्थमादाय सः वदति न तस्य प्रतिमा अस्ति, भगवतः मूर्तिर्नास्ति, अतः तत्र सर्वैरपि यद्यत् क्रियते मूर्तिपूजा इदं विरुद्धं, श्रुतिविरुद्धम् इदम् इति सः वदति। इत्युक्ते ते सर्वेपि ये भगवन्मूर्तीनां विध्वंसकाः भवन्ति तत्कुलीनः सः, तत्कुलोत्पन्नः सः कश्चित्। तत्र तत्कुलोत्पन्नः तत्कार्ये श्रद्धावांश्च तत्कार्ये। यतोहि तत्कुलोत्पन्नाः अपि केचन साधवः भवितुमर्हन्ति विरलतया, तथापि सः तत्कुलोत्पन्नः तत्र श्रद्धावांश्च तादृशकार्ये। अतः एवं रीत्या सः प्रचारं कुर्वन् सः जनान् प्रतारयन् आस्ते। एवं रीत्या बहवः जनाः, एकः न बहवः जनाः सन्ति तत्र शास्त्राणां तत्र अंशतः अध्ययनं कृत्वा सम्प्रदायरीतिम् अजानानाः एवं रीत्या बहवः जनान् प्रतारयन्तः सन्ति। अतः वस्तुतः शास्त्रेषु किं प्रतिपादितमस्ति इत्येतत् सम्यक् अवगन्तव्यं भवति। एवं रीत्या अवगतिश्च ईदृशेषु परिसरेषु भवितुमर्हति। एतादृशपरिसरेषु भवद्भिः सर्वैरपि तत्र शास्त्राणाम् अध्ययनं क्रियमाणं वर्तते। अत्रत्याश्च अध्यापकाः यथा सम्प्रदायं शास्त्राण्यधीत्य शास्त्रेषु कृतभूरिपरिश्रमाः व्यपदेशयोग्याश्च सन्ति। अतः तेभ्यः सर्वानपि विषयान् सम्यक् ज्ञात्वा विशेषतः परिश्रमं कृत्वा यदर्थमत्र समागताः सन्ति भवन्तः सर्वेपि तं विद्याभ्यासं सम्यक् कृत्वा शास्त्रेषु सम्यक् ज्ञानम् अवाप्तव्यम्। एवं रीत्या ये जनाः लोके अस्मदीय धर्मस्य विषये अन्यथा प्रचारं कुर्वन्ति तेषां प्रचाराणाम् अवकाशो मा भूत्। ते निराकर्तव्याः अस्माभिः। तदर्थं ज्ञानम् अस्माभिः अवाप्तव्यं भवति। यतोहि अस्मद्ग्रन्थेषु वा अस्मदीयधर्मे वा समाधानरहितः कोऽप्याक्षेपो नास्ति। आक्षेपाः भवितुमर्हन्ति, सर्वेष्वपि सिद्धान्तेषु केचन आक्षेपाः भवितुमर्हन्ति, परन्तु आक्षेपो भवति इति कृत्वा सिद्धान्तः निराकरणीयः इति नैव वक्तुं शक्यते। आक्षेपाणां समाधानं नास्ति चेत् तदानीं सः सिद्धान्तः त्याज्यः। आक्षेपमात्रेण न कोऽपि सिद्धान्तः हेयो भवति। आक्षेपस्य समाधानं सम्यक्तया समाधानं न लब्धं चेदेव स सिद्धान्तः अस्माभिः हेयः भवति। परन्तु अस्माकं यः सिद्धान्तः, अस्माकं यो धर्मः, अस्माकं या साम्प्रदायिकविद्या वर्तते, अत्र सर्वेषामपि आक्षेपाणां समाधानानि सन्ति। अतः एवं रीत्या अन्यथा ये प्रचारं कुर्वन्ति तेषां प्रचारः अवश्यं निराकर्तव्यः। तदर्थं प्रथमतः ज्ञानम् अपेक्षितं। तादृशं ज्ञानञ्च एतादृशेषु परिसरेषु अस्माभिः अवाप्तुं शक्यते। अतः
एवं रीत्या अत्र सम्यक्तया पूर्वोक्तरीत्या सम्यक् विद्याभ्यासं कृत्वा सत्पुरुषाणां मार्गमनुसृत्य सर्वैरपि सौजन्येन विद्याभ्यासं कृत्वा सर्वेपि सज्जनाः भूत्वा पूर्वोक्तरीत्या न केवलं वैदुष्यं पर्याप्तं किन्तु विवेकोऽपि आवश्यकः। विवेकिनः भूत्वा सर्वेपि कृतार्थाः भवन्तु इति अस्मिन् सन्दर्भे वयम् आशास्महे। अद्य पूर्वोक्तरीत्या 30 अयं वार्षिकोत्सवः समनुष्ठीयमानो वर्तते। वर्षद्वय अनन्तरम् अयं वार्षिकोत्सवः समनुष्ठीयमानो वर्तते। अस्माभिः प्रतिवर्षं वार्षिकोत्सवद्वये अस्माभिः भागः गृह्यते। एकः वार्षिकोत्सवः अस्मत् सद्विद्यासञ्जीवनी संस्कृतमहापाठशालायाः वार्षिकोत्सवः। सः वार्षिकोत्सवः अस्मत्सन्निधावेव प्रतिवर्षम् अनुष्ठीयते। एवमेव द्वितीयः वार्षिकोत्सवः अयं विद्यापीठस्य अयं वार्षिकोत्सवः प्रतिवर्षम् अस्मत्सन्निधौ अनुष्ठीयमानः वर्तते। प्रतिवर्षम् इदं वार्षिकोत्सवद्वयं विहाय अन्यः कोऽपि वार्षिकोत्सवः नियमेन अस्मत्सन्निधौ नानुष्ठीयते। एतादृशः वार्षिकोत्सवः प्रतिवर्षम् अत्र अनुष्ठीयमानः वर्तते। अतः अस्मत्पाठशालायाः वार्षिकोत्सवः यथा अस्माकं प्रीतिकरः अस्ति एवमेव अयमपि वार्षिकोत्सवः, अयमपि परिसरः यथा अस्माकं पाठशाला अस्माकं प्रीतिभाजनं वर्तते एवमेव अयमपि परिसरः अस्माकं प्रीतिभाजनमस्ति। अत्रत्याः सर्वेपि अध्यापकाः सर्वेपि छात्राश्च अस्माकं प्रीतिभाजनानि सन्ति। अतः अस्मिन् सन्दर्भे अत्रत्यानां सर्वेषामपि अध्यापकानां विदुषां एवं सर्वेषामपि छात्राणां सर्वेषामपि कर्मकराणां च श्री शारदा चन्द्रमौळीश्वरयोः अस्मद्गुरूणां च परमानुग्रहेण भूयांसि श्रेयांसि भवन्तु इति वयम् आशास्महे। एवमेव अस्य परिसरस्य यः सर्वोत्कर्षः वर्तते अयं सर्वोत्कर्षोऽपि सदा अनुवर्तताम्। अस्य उत्कर्षस्य ह्रासः कदापि न भवेत्। अस्य परिसरस्य पुरस्कारपरिसरः इति प्रसिद्धिः वर्तते। अयं पुरस्कारपरिसरः इति प्रसिद्धिः सर्वदा भवेत्, इतोपि वर्धताम् इति अस्मिन् सन्दर्भे वयम् आशास्महे। पुरस्कारपरिसरः तिरस्कारपरिसरो मा भूत्, सर्वदापि अयं पुरस्कारपरिसर एव भवेत् इति भगवतः अनुग्रहेण एवमेव अस्य परिसरस्य प्रसिद्धिः इतोपि वर्धताम् इति अस्मिन् सन्दर्भे वयम् आशास्महे। श्री शारदा चन्द्रमौळीश्वरयोः अस्मद्गुरूणां च अनुग्रहेण सर्वेषां भूयांसि श्रेयांसि भवन्तु इति पुनरेकवारम् आशास्महे। अस्मिन् वार्षिकोत्सवसन्दर्भे मैसूरु महासंस्थानतः राजमाता प्रमोदादेवी समागता वर्तते। सा संस्कृतभाषायाः विषये अस्माकं सनातनधर्मसंस्कृतेश्च विषये महान्तम् आदरम् आवहन्ति अत्र समागता वर्तते। भवतां सर्वेषामपि आह्वानमनुरीकृत्य अत्र महत्या श्रद्धया समुपागता वर्तते। तस्या अपि अस्मिन् सन्दर्भे अस्माभिः आशिषः वितीर्यन्ते। एवमेव रमाकान्तपाण्डे महोदयाः अत्र समागताः सन्ति। तेभ्योऽपि अस्मिन् सन्दर्भे नारायणस्मरणपूर्वकम् आशिषः वितीर्यन्ते। एवमेव सर्वेभ्योऽपि पुनरेकवारम् आशिषः वितीर्य अस्मात् भाषणात् विरमामः। हर नमः पार्वतीपतये, हर हर महादेव।